अथ नवमोऽध्यायः। मैत्रेय उवाच। त एवमुत्सन्नभया उरुक्रमे पितावनामाः प्रयुस्त्रिविष्टपम् सहस्रशीर्षापि ततो गरुत्मता मधुर्वनं भृत्य दिदृक्षया गतः स वैधिया योगविपाकतीव्रया हृत्पद्मकोशे स्फुरितं तडित्प्रभम् तिरोहितं सहसैवोपलक्ष्य बहिस्थितं तदवस्थं ददर्श तद्दर्शनेनागतसाध्वसः क्षिता ववन्दताङ्गं नियमय्य दण्डवत् दृग्भ्यां प्रपश्यन् प्रपिबन्निवार्भकश्चुम्बन्निवास्येन भुजैरिवाश्लिषन् सतं विवक्षन्तमतद्विधं हरिर्ज्ञात्वा सर्वस्य च हृद्यवस्थितः कृताञ्जलिं ब्रह्ममयेन कम्बुना पस्पर्शबालं कृपया कपोले स वै तदैव प्रतिपादितां गिरम् देवीं परिज्ञातपरात्मनिर्णयः तं भक्तिभावोऽभ्यगृणाद सत्वरं परिश्रुतोरुश्रवसं ध्रुवक्षितिः ध्रुव उवाच। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरः स्वधाम्ना अन्याश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् एकस्त्वमेव भगवन्निदमात्मशक्त्या मायाख्ययोरुगुणया महदाद्यशेषं सृष्ट्वानुविश्य पुरुषस्तदसद्गुणेषु नानेवदारुषु विभावसुवद्भिभासि त्वद्दत्तया वयुनयेदमचष्टविश्वम् सुप्तप्रबुद्ध इव नाथ भवत्प्रपन्नः तस्यापवर्ग्य शरणं तव पादमूलम् विस्मर्यते कृतविदा कथमार्तबन्धो नूनं विमुष्टमतयस्तव मायया ते ये त्वां भवाप्यय विमोक्षणमन्यहेतोः अर्चन्ति कल्पकतरुं कुणकोपभोग्यम् इच्छन्ति यत्स्पर्शजं निरयेऽपि नृणां या निर्वृतस्तनुभृतां तव पादपद्म ध्यानाद्भवज्जनकथाश्रवणेन वा स्यात् सा ब्रह्मणि स्वमहिमन्यपि नाथमाभूत् किं त्वन्तकासि लोपितात् पततां विमानात् भक्तिं मुहुः प्रवहतां त्वयि मे प्रसङ्गो भूयादनन्तमहताममलाशयानां येनाञ्जसोल्बणमुरुव्यसनं भवाब्धिं नेशे भवद्गुणकथामृतपानमत्तः तेन स्मरन्त्यतितरां प्रियमीशमर्त्यम् ये चान्वदः सुतसुहृद्गृहवित्तदाराः ये त्वब्जना भवधीयपदारविन्द सौगन्ध्यलुब्धहृदयेषु कृतप्रसङ्गाः तिर्यङ्नगद्विजसरीसृपदेव दैत्यम् अर्त्यादिभिः परिचितं सदसद्विशेषं रूपं स्थविष्टमजते महदाद्यनेकं नातः परं परमवेद्मि न यत्र वादः कल्पान्त एतदखिलं जठरेण गृह्णन् शेते पुमान् त्वदृगनन्तसखस्तदङ्के यन्नाभिसिन्धुरुह काञ्चन लोकपद्म गर्भेद्युमान् भगवते प्रणतोऽस्मि तस्मै त्वं नित्यमुक्तपरिशुद्ध विबुद्ध आत्मा कूटस्थ आदिपुरुषो भगवान्स्त्र्यधीशः यद्बुद्ध्यवस्थितिमखण्डितया स्वदृष्ट्या द्रष्टा स्थितावधिमखो व्यतिरिक्त आस्ये यस्मिन् विरुद्धगतयो यनिशं पतन्ति विद्यादयो विविधशक्तय आनुपूर्व्यात् तद्ब्रह्म विश्वभवमेकमनन्तमाद्यम् आनन्दमात्रमविकारमहं प्रपद्ये सत्याशिषो हि भगवांस्तव पादपद्मम् आशीस्तथानुभजतः पुरुषार्थमूर्तेः अप्येवमर्य भगवान् परिपाति दीनान् वाश्रेव वत्सकमनुग्रहकातरोऽस्मान्। मैत्रेय उवाच। अथाभिष्ठुत एवं वै तत्सङ्कल्पेन धीमता भृत्यानुरक्तो भगवान् प्रतिनन्द्येदमब्रवीत्। श्रीभगवानुवाच। वेदाहं ते व्यवसितं रिधिराजन्यबालक तत्प्रयच्छामि भद्रं ते दुरापमपि सुव्रत नान्यैरधिष्ठितं भद्र यद्भ्राजिष्णु ध्रुवक्षिति यत्र ग्रहर्षताराणां ज्योतिषां चक्रमाहितं मेढ्याङ्गो चक्रवत्स्थास्नु परस्तात् कल्पवासिनां धर्मोऽग्निः कश्यपः शुक्रो मुनयो वैवनौकसः चरन्ति दक्षिणीकृत्य भ्रमन्तो यत्सतारकाः प्रस्थिते तु वनं पित्रा दत्त्वा गां धर्मसंश्रयः 37 रक्षिताव्याहतेन्द्रियः तद्भ्रातर्युत्तमे नष्टे मृगयायां तु तन्मनाः अन्वेषन्ति वनं माता दावाग्निं सा प्रवेक्षति इष्ट्वा मां यज्ञहृदयं यज्ञैः पुष्कलदक्षिणैः भुक्त्वा चेहाशिषः सत्य अन्ते मां संस्मरिष्यसि ततो गन्तासि मत्स्थानं सर्वलोकनमस्कृतम् उपरिष्टादृशेभ्यस्त्वं यतो नावर्तते गतः। मैत्रेय उवाच। इत्यर्चितः स भगवान् अतिदिश्यात्मनः पदं बालस्य पश्यतो धाम स्वमगात् गरुडध्वजः सोऽपि सङ्कल्पजं विष्णोः पादसेवोपसादितं प्राप्य सङ्कल्पनिर्वाणं नातिप्रीतोऽभ्यगात्पुरम्। विदुर उवाच। सुदुर्लभं यत्परमं पदं हरेर्मायाविनस्तच्चरणार्चनार्जितं लब्ध्वाप्यसिद्धार्थमिवैकजन्मना कथं स्वमात्मानममन्यतार्थवित्। मैत्रेय उवाच। मातुः सपत्न्या वाग्बाणैर्हृदे विद्धस्तु तान् स्मरन्
नैच्छन्मुक्तिपतिर्मुक्तिं तस्मात्तापमुपैवान्। ध्रुव उवाच समाधिना नैकभवेन यत्पदं विदुः सनन्दादय ऊर्ध्वरेतसः मासैरहं षड्भिरमुष्यपादयोश्छायामुपेत्यापगतः पृथङ्मतिः। अहो बत ममानात्म्यं मन्दभागस्य पश्यत भवच्छिदः पादमूलं गत्वा याचे यदन्तवत् मतिर्विदूषिता देवैः पतद्भिरसहिष्णुभिः। यो नारदवचस्तथ्यं नाग्राहि शमसत्तमः देवीं मायामुपाश्रित्य प्रसुप्त इव भिन्नदृक् तप्ये द्वितीयेऽप्यसति भ्रातृभ्रातृव्यहृद्रुजा मयि तत्प्रार्थितं व्यर्थं चिकित्सेव गतायुषी प्रसाद्य जगदात्मानं तपसा दुष्प्रसादनं भवच्छिदमयाचेऽहं भवं भाग्यविवर्जितः स्वराज्यं यच्छतो मोढ्यान् मानो मे भिक्षितो बत ईश्वरात् क्षीणपुण्येन फलीकारानिवाधनः। मैत्रेय उवाच न वै मुकुन्दस्य पदारविन्दयो रजोजुषस्ताद्भवादृशा जनाः वाञ्छन्ति तद्य समृतीर्थमात्मनो यदृच्छया लब्धमनः समृद्धयः आकर्ण्यात्मजमायान्तं सम्परित्य यथागतं राजा न श्रद्धते भद्रम् अभद्रस्य कुतो मम श्रद्धाय वाक्यं देवर्षेर्हर्षवेगेन धर्षितः वार्ताहर्तुरतिप्रीतो हारं प्रासान्महाधनं सदश्वं रथमारुह्य कार्तस्वरपरिष्कृतं ब्राह्मणैः कुलवृद्धैश्च पर्यस्तो मात्यबन्धुभिः शङ्खदुन्दुभिनादेन ब्रह्मघोषेण वेणुभिः निश्चक्रामपुरात्तूर्णम् आत्मजा भीक्षणोत्सुकः सुनीतिः सुरुचिश्चास्य महिष्यौ रुक्मभूषिते आरुह्य शिबिकां सार्धम् उत्तमेनाभिजग्मतुः तन्दृष्ट्वोपवनाभ्याश आयान्तं तरसा रथात् अवरुह्य नृपस्तूर्णम् आसाद्य प्रेमविह्वलः परिरेभेऽङ्गजं दोर्भ्यां दीर्घोत्कण्ठमनः श्वसन् विश्वक्सेनाङ्घ्रिसंस्पर्श हताशेषागबन्धनम् अथा जिग्रन्मुहुर्मूर्ध्नि शीतिर्नयनवारिभिः स्नापयामास तनयं जातोद्दाममनोरथः अभिवन्द्य पितुः पादा वाशीर्भिश्चाभिमन्त्रितः न नाम मातरौ शीर्ष्णा सत्कृतः सज्जनाग्रणीः सुरुचिस्तं समुत्थाप्य पादावनतमर्भकं परिष्वज्यः जीवेति बाष्पगद्गदया गिरा यस्य प्रसन्नो भगवान् गुणैर्मैत्रादिभिर्हरिः तस्मै नमन्ति भूतानि निम्नमाप इव स्वयम् उत्तमश्च ध्रुवश्चोभा वन्योन्यं प्रेमविह्वलौ अङ्गसङ्गादुत्पुलका वस्त्रौघं मुहुरुहतुः सुनीतिरस्य जननी प्राणेभ्योऽपि प्रियं सुतम् उपगुह्य जहावाधिं तदङ्गस्पर्शनिर्वृता पह्यस्तनाभ्यां सुस्राव नेत्रजैः सलिलैः शिवैः तथा विसृज्यमानाभ्यां वीरवीरसुवो मुहुः तां शशंसृजनाराज्ञीं दिष्ट्या ते पुत्र आर्तिः प्रतिलब्धश्चिरं नष्टो रक्षिता मण्डलं भुवः अभ्यर्चितस्त्वया नूनं भगवान् प्रणतार्तिः यदनुध्यायिनो धीरा मृत्युं जिज्ञुः सुदुर्जयं लाल्यमानं जनैरेवं ध्रुवं स भ्रातरं नृपः आरोप्य गरणीमृष्टः स्तूयमानो विशत्पुरं तत्र तत्रोपसङ्क्लिप्तैर्लसन्मकरतोरणैः सवृन्दैः कदलीस्तम्भैः पूगपोतैश्च तद्भिदैः चूतपल्लववासस्रं मुक्तादामविलम्बिभिः उपस्कृतं प्रतिद्वारम् अपां कुम्भैः सदीपकैः प्राकारैर्गोपुरागारैः शातकुम्भपरिच्छदैः सर्वतोऽलङ्कृतं श्रीमद् विमानशिखरद्युभिः मृष्टचत्वररथ्याट्ट मार्गं चन्दनचर्चितं लाजाक्षतैः पुष्पफलैस्तण्डुलैर्बलिभिर्युतं ध्रुवाय पथि दृष्टाय तत्र तत्र पुरस्त्रियः सिद्धार्थाक्षत दध्यम्भु दूर्वा पुष्पफलानि च उपजह्नुः प्रयुञ्जाना वात्सल्यादाशशः सतीः शृण्वस्तद्वल्गुगीतानि प्राविशद्भवनं पितुः महामणिव्रातमये स तस्मिन् भवनोत्तमे लालितो नितरां पित्रा निवसद्दिवि देववत् पयः फेननिभाशय्या दान्तारुक्मपरिच्छदाः आसनानि महार्हाणि यत्र रौक्मा उपस्कराः यत्र स्फटिककुड्येषु महामारकतेषु च मणिप्रदीपा आभान्ति ललना रत्नसंयुताः उद्यानानि च रम्याणि विचित्रैरमरद्रुमैः कूजद्विहङ्गमिथुनैर्गायन्मत्तमधुव्रतैः वाप्यो वैदुर्यसोपानाः पद्मोत्पलकुमुद्वतीः हंसकारण्डबकुलैर्दुष्टाश्चक्राभसारसैः उत्तानपादो राजर्षिः प्रभावं तन्नयस्य तं श्रुत्वा दृष्ट्वाद्भुततमं प्रपेदे विस्मयं परं वीक्ष्योढवयसं तं च प्रकृतीनां च सम्मतम् अनुरक्तप्रजं राजा ध्रुवं चक्रे भुवः पतिम् आत्मानं च प्रवयस माकलय्य विशाम्पतिः वनं विरक्तः प्रातिष्ठद् विमृशान्नात्मनो गतिम्
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे ध्रुवराज्याभिषेकवर्णनं नाम नवमोऽध्यायः। श्रीकृष्णार्पणमस्तु।